जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। मातृभूमि सन्मानः निष्ठा च कदापि न्यूनी भवितुं नार्हति इति पंक्तिरियं पाठयति। यया भूम्या श्रीरामकृष्णयोः पदस्पर्शः अनुभूतः तादृशी इयं पावनी भूमिः। यस्यां ऋषिभिः तपः आचरितं तादृशी इयं भूमिः। जगद्विषयकं तथ्यं प्रतिपादयन्तः अपौरुषेयाः वेदाः यत्र प्रकटीभूताः सेयं भूमिः। अतएव इयं केवलं भूमिः न, इयं तु संस्कृतिः। नमो नमः सर्वेभ्यः। अहं कुमारी करम्बेळ्कर् अमृता टिळक महाराष्ट्र विद्यापीठतः अस्मि। प्रजातन्त्रस्य जननीतः विश्वमित्रपर्यन्तं भारतदेशः इत्यमुं विषयम् अधिकृत्य नः मातृभूम्याः अद्भुतप्रवासस्य परिचयं कारयामि। सुजलं सुफलं सर्वसम्पन्नं समृद्धम् अस्मद् राष्ट्रं यन्नाशयितुं बहुभिः देशैः बहवः प्रयत्नाः कृताः। तथापि अस्मद् राष्ट्रं महता उत्साहेन सामर्थ्येन पुनः एकवारं न केवलं जगन्मित्ररूपेण अपि तु विश्वगुरुरूपेण स्थितमस्ति।